अथ नवमः सर्गः। वाली नाम मम भ्राता ज्येष्ठः शत्रुनिषूदनः। पितुर्बहुमतो नित्यम् मम चापि तथा पुरा। पितर्युपरते तस्मिन् ज्येष्ठोऽयमिति मन्त्रिभिः। कपीनामीश्वरो राज्ये कृतः परमसम्मतः। राज्यम् प्रशासतस्तस्य पितृपैतामहम् महत्। अहम् सर्वेषु कालेषु प्रणतः प्रेष्यवत्स्थितः। मायावी नाम तेजस्वी पूर्वजो दुन्दुभेः सुतः। तेन तस्य महद्वैरम् वालिनः स्त्रीकृतम् पुरा। स तु सुप्ते जने रात्रौ किष्किन्धाद्वारमागतः। नर्दति स्म सुसंरब्धो वालिनम् चाह्वयद्रणे। प्रसुप्तस्तु मम भ्राता नर्दतो भैरवस्वनम्। श्रुत्वा नममृषे वाली निष्पपात जवात्तदा। स तु वैरिस्रतः क्रोधात् तम् हन्तुमसुरोत्तमम्। वार्यमाणस्ततस्त्रीभिर्मया च प्रणतात्मना। स तु निर्धूय सर्वान्नो निर्जगाम महाबलः। ततोऽहमपि सौहार्दान्निःसृतो वालिना सह। स तु मे भ्रातरम् दृष्ट्वा माम् च दूरादवस्थितम्। असुरो जातसन्त्रासः प्रदुद्रावतदाभृशम्। तस्मिन् द्रवति सन्त्रस्ते ह्यावान् द्रुततरङ्गतौ। प्रकाशोऽपि कृतो मार्गश्चन्द्रेणोद्गच्छता तदा। स तृणैरावृतम् दुर्गम् धरण्या विवरम् महत्। प्रविवेशासुरो वेगादावामासाद्यविष्ठितौ। तम् प्रविष्टम् रिपुम् दृष्ट्वा बिलम् रोषवशम् गतः। मामुवाच ततो वाली वचनम् क्षुभितेन्द्रियः। इह तिष्ठाद्य सुग्रीव बिलद्वारि समाहितः। यावदत्र प्रविश्याहम् निहन्मि समरे रिपुम्। मया त्वेतद्वचः श्रुत्वा याचितः स परन्तपः। शापयित्वा च माम् पद्भ्याम् प्रविवेश बिलम् ततः। तस्य प्रविष्टस्य बिलम् साग्रः संवत्सरो गतः। स्थितस्य च बिलद्वारि सकालो व्यत्यवर्तत। अहम् तु नष्टम् तम् ज्ञात्वा स्नेहादागतसम्भ्रमः। भ्रातरम् न प्रपश्यामि पापशङ्कि च मे मनः। अथ दीर्घस्य कालस्य बिलात् तस्माद्विनिःसृतम्। सफेनम् रुधिरम् दृष्ट्वा ततोऽहम् वृषदुःखितः। नर्दतामसुराणाम् च ध्वनिर्मे श्रोत्रमागतः। नरतस्य च सङ्ग्रामे क्रोशतोऽपि स्वनो गुरोः। अहम् त्ववगतो बुद्ध्या चिह्नैस्तैर्भ्रातरम् हतम्। पिधाय च बिलद्वारम् शिलया गिरिमात्रया। शोकार्तश्चोदकम् कृत्वा किष्किन्धामागतः सखे। गूहमानस्य मे तत्त्वम् यत्नतो मन्त्रिभिः श्रुतम्। ततोऽहम् तैः समागम्य समेतैरभिषेचितः। राज्यम् प्रशासतस्तस्य न्यायतो मम राघव। आजगामरिपुम् हत्वा दानवम् स तु वानरः। अभिषिक्तम् तु माम् दृष्ट्वा क्रोधात् संरक्तलोचनः। मदीयान्मन्त्रिणो बद्ध्वा परुषम् वाक्यमब्रवीत्। निग्रहे च समर्थस्य तम् पापम् प्रति राघव। न प्रावर्तत मे बुद्धिर्भ्रातृगौरवयन्त्रिता। हत्वा शत्रुम् समे भ्राता प्रविवेशपुरम् तदा। मानयंस्तम् महात्मानम् यथावच्चाभिवादयम्। उक्ताश्च नाशिषस्तेन प्रहृष्टेनान्तरात्मना। नत्वा पादावहन्तस्य मुकुटेनास्पृशम् प्रभो। अपि वाली मम क्रोधान्न प्रसादम् चकारसः। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये किष्किन्धाकाण्डे नवमः सर्गः।